नमः शिवाय ओम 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 सतरुद्राध्याय सर्वशिवाय त्रिछन्दां सतुर्देवताकार्तिकमुकारसत्यमकारकमञ्जमानस्य सकलपापदुरिरक्षकारणार्थं रुद्राभिषेकोर्पणे विनियोगः श्वेतवासयमादयन्तावप्रतिष्ठं कृष्णाभ्यां नवोऽध्यायविंशतिजन्मनामप्रतिहिर्वायति प्रजा मध्ये वदेना समश्चकपक्षतव्यां स्वाहा मूर्धानुवर्धन्तकृत्याम स्वानुरमृगाजातमुग्धिं कविं सम्राजमधुमिर्मानवा सर्वात्मन्यवतामधराभ्यामोस ॐ मर्मानिधे भ्रमणाच्छादयामि सुमस्त्वा राजा मृजनामस्तापुरपरिं कृत्वा वदन्तु त्वां ॐ प्रमुञ्च धर्मनस्तो मोहेरात्रजामादाश्चतस्तैषमोरादा भवन्तिष्ठिकाभ्यामोस ॐ मानस्तोगेतमिमानायुष्मानभोषमानवस्ते सदविद्वा करदमुष्टाभ्यामस्त्राय भट ध्यानम् उपरे टिके पकौ शिवलिंग उपरे आगे। ओम नमस्ते रुद्रमन्यगौतोतैषवे नमः बाहुभ्यां नुदते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वासं तमया गिरिसन्दा विजाकसि जामि सङ्गिरिसन्दहस्ते विवर्चस्तव शिवां दुर्गां कुर्मायितुं श्रीमुर्गं जगदशिवे नमस्ता त्वां गिरिसाध्यापदांसि यथानाः सर्वविजगदक्ष्मकं सुमना सतत्यवोचदधिभगता प्रथमौचदिशगैकं चतुर्वातु धान्यं धराधिपरासुरसुस्थां गौरमौजसमङ्गला जय जय रुद्राभिषो दिक्षुसुजा सहस्रसुवै अदृश्यं अदृश्यं दहाब्जः सदृष्टं मणियातिराः नमस्तु निर्वाय सहस्राध्याय मेघसियोतो यः सद्मानवं नमः प्रमुञ्च धर्मरस्तो मोहिराग्निर्जमादा सदास्तैषवपराधा हो विद्यं नरकवर्जिनं शल्यमानवादा अनै सन्न्यसैषवामृतं संगतियात धर्मेरुत्तमस्तिरोधमतया स्वामी स्वतस्मय भयां परमज ॐ बलिते धर्मरे स्वामी स्वदा धातिस्वायस्मिन् मम सहस्राग्निं शल्यानामुखासुराः सुमनाभोगमस्तायुधानायामदाय तिष्ठव्यवाभ्यामतनमो बाहुभ्यां तपधर्मनिमानमहं तपतमानो भगं छन्दमुदमानुचितं मामानुपसितरमोदमानमानाः प्रियास्तन्वरुद्ररिषाः मानस्तोकयतनिमानाय सुमानवो सुमानवस्ते सुविशामानविरानुध्वान्यवधन्तः सदविद्वाहवामहे ॐ नमो हिरण्यवाहवे श्रीनान्नदिशानुजपतये नमो नमो दक्षभ्यो दिगेशभ्यः पशूनां पतये नमो नमः सद्विन्द्रात्मकपतये पथिनां पतये नमो नमो हरिकेशायोपविद्रे पुष्टानां पतये नमो नमो भवन्द्रसाध्यादिनेनानां पतये नमो नमो भवस्वय देवतां पतये नमो नमो रुद्रायातदायिने क्षेत्राणां पतये नमो नमः समासूतायाहं देवनानां पतये नमो नमः शावो नमो रोहिताय स्थापतवृक्षाणां पतये नमो नमो भुवन्तदेवादस्मृताय सिद्धिनां पतये नमो नमो मन्त्रिणे मार्याय योगक्षाणां पतये नमो नमः उच्चैर्घोषाय कृतदेवतिनां पतये नमो नमः कृष्णाय तया धावते सद्भानां पतये नमो नमः समानाय निव्याधिनाभ्याधिनीनां पतये नमो नमः भगवायस्ते निषङ्गिणे स्तेनानां पतये नमो नमो नीचैरविपरिचराय रम्यानां पतये नमो नमो पञ्चदे परिपञ्चदे स्थायूनां पतये नमो नमो निषङ्गिणे सुमतसुस्कराणां पतये नमो नमः सुखाय भोजिकां सद्वमुक्षतां पतये नमो नमो श्रीमद्भ्यो नभ्यन्तरद्धिवृन्दानां पतये नमो नमो श्रीशिणे गिरिजराय कुलुञ्जानां पतये नमो नमः श्रीमद्भ्यो यस्य नमो नमः तन्वात्मदाङ्गस्यो नमो नमः आयस्यभ्योऽस्यभ्यश्च वो नमो नमो विसृजभ्यो विद्येभ्यश्च वो नमो नमः स्वमद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानिभ्यासनिभ्यश्च वो नमो तिष्ठद्वदामभ्यश्च वो नमो नमः शवाभ्यः सभापतिभ्यश्च वो नमो नमः स्वेभ्यो स्वपतिभ्यश्च वो नमः व्याधिनिभ्यश्च वो गुणामित्रभूतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यश्च वो नमो नमो विरुभ्यो विश्वरूपेभ्यश्च वो नमो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो रथिभ्यश्च वो नमो नमः क्षेत्रभ्यः सङ्ग्रहेत्रेभ्यश्च वो नमो नमः महद्भ्यो रघुभ्यश्च वो नमो नमस्तच्छभ्यो रथकारिभ्यश्च वो नमो नमः कुलाभ्यः परमानुभ्यश्च वो नमो नमः साधुभ्यश्च वो नमः सुनिभ्यश्च वो नमः स्वभ्यः स्वापतिभ्यश्च वो नमो भाजनुकाय नमः सर्वाजन सुमतजनकाय नमः वर्धने पुत्रकैसाय नमः सहस्राभ्यः यत् सदधर्माय धर्मगिरि सजात श्रीष्ठा जन्ममे षष्ठवाचे सुमते जन्म ह्रस्वाय वामनाय जन्म तेजवर्षयते नमः धास जन्म क्रिया जन्म भाज नवासमिताधिराज नमस्क्रियाज शिव्याज नमोर्याज धान्याज नमाद्याज दिव्याज नमो ज्येष्ठाज कनिष्ठाज पूर्वजाज वरजाज मध्वाज प्रगल्भाज मजन्याज पुण्याज नमः शौर्याज सज्जाज मजाम्याज खेम्याज मसुर्याज मधान्याज मर्याज कल्याज नमो वन्याज। स्वाय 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 सुराय अमर्दिने जन्मौरुणे जमरुधिरे जन्मसुता सुरसिनाय जन्मदुर्भ्याय हनन्याय नमो धृष्णवे च परमपुरुषाय जन्मसंगणे च सुमतिक्रणे च विजाय जने जन्मस्वायुधा यच सुधर्मणे जन्मस्तुत्याय मध्याय जन्मकाट्याय जन्मव्याय जन्मकुल्याय समस्याय जन्मनाद्याय जन्मसन्ताय जन्मकुल्याय मध्याय जन्मध्याय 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 जन्मद्युत्याय जन्मस्याय जन्मस्याय जन्माद्याय जन्मस्याय जन्मास्तुत्याय जन्मास्त्वाय नमः स्वभाय रुद्राय नमस्ताभ्राय रुणाय नमः संगमय नमः सुमतय नमः भीमाय नमः धाय नमः धाय नमः उदयाय नमः जन्मख्यम्याय नमः स्थानाय नमः संभवाय मय भवाय नमः शंकराय नमः ईश्वराय नमः शिवाय शिवतराय नमः मार्गाय मार्गाय नमः प्रणाय चतुर्णाय नमः त्रिध्याय कुल्याय नमः सत्याय नमः नमः सुगत्याय नमः भाजाय नमः कुंजलाय क्षयणाय नमः कमर्दिने नमः दैनय नमः दिन्याय नमः ध्याय नमः ध्याय नमः श्याय नमः सर्व्याय नमः हत्याय नमः ध्याय नमः स्याय नमः घाट्याय नमः वरिष्ठाय नमः सत्याय हरित्याय नमः सव्याय नमः स्याय नमः लोप्याय नमः व्याय नमः वरजाय सुप्रजाय नमः वर्णाय नमः सदाय नमः वर्णाय नमः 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 जगद्वद नमः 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 देवानागुमहेभ्यो नमः विच्छिनत्तेभ्यो नमः आत्मविद्याभ्यो संस्मृतरुद्रललिता सामसनाम ब्रह्मानन्दनामतदैमारुद्राय नमः समर्पणक्षेत्रामरामदासमसौपदे चतुष्पद विष्णुशंकरादस्विनाथमजातरुद्रशिवातनहोसुरा विश्वाभैवतिवादसमकजवानमसे परिणद्रस्य नमस्ते सहस्राणि सहस्रबाहु तवयतयाता सारसारभोर्मराज्ञामुदाकृति असङ्ख्याता सहस्राणि रुद्राभिमां सागुं स्वयभद्रपादमसे अस्मिन्यं दत्तभद्रपादि सागुं स्वयभद्रपादमसे नीलगिरिवासिकण्डादिममुद्रापसिदाति सागुं सहस्रभद्रपादमसे नीलगिरिवासिकण्डा सर्वाधाक्षमाचराहते सागुं सहस्रभद्रपादमसे पृथ्वीसुन्दरान्यग्रहाते सागुं सर्वधर्मात्मसे मुखानाथरुचिका सागुं सागुं सर्वधर्मात्मसे जपदां तेषाकुं सहस्रयेण भद्रवान्तरमसि जयन्तधानि तेषाकुं सहस्रेण भद्रवान्तरमसे जयनेषु भाद्रेषु नाम तेषाकुं सहस्रेण भद्रवान्तरमसे जयतावन्तशुभयाकुं सहस्रमितस्ते तेषाकुं सहस्रेण भद्रवान्तरमसे नमस्तुभ्यं भद्रं साम्प्रसं सर्वत्र सुराजनाथ दशद्भातव्य नमस्तु धर्मत्वगुणयं तमेषां च भगवानमस्तु भद्रं सामाते सुमते तमेषां च भद्माः हरे मा नमस्ते रुद्रमन्नमोदशमे नमो व्यामतनमं दातनशिवात्मनो घोरापापकासिन्धयानस्तवासिन्धमयागिरिसिन्धाविजाकसिजामिशङ्किरिसन्धास्तिमग्नस्तमशिवां पूर्वाय पुंसै पूर्वं जगदशमे नमस्सात्वां सा सर्वदामसि यथानः सम्मर्जगदाश्वकं सुमनासाद्यमजगदापदमदशमायुं सर्वां धान्यन्तराजिपरास्मो स्वस्तां प्रणुमसुमलात् जय जय नगुरुद्रापदगदासमसात्मवसमत्रमत्रमकुलदा उत्तरमवादृशन्नदृशन्नदाध्यासदृशमणयातनानमस्तुतगदाय सहस्राख्यातृष्णोऽसम्मानं प्रमुञ्च धर्मकस्तोवैराक्तोर्जामादास्तदास्तैः भोविद्यं धर्मवर्धिनं शल्लवाणवावतानं सन्निशैशवावनसंसङ्गति याते ओम नमस्ते हवस्य सुरतीय नमस्ते अस्मर्तीय अन्यास्य स्वन्तोहितय बाबुस्मभ्यं शुभम ओम नमस्ते अस्मृते नमस्ते स्तनैत्रवे नमस्ते मम स्वासं यते विश्वकर्माय वयं स्वमृतमधुरदामयावन्दमयेन्द्रभागस्वाश्रमगान स्वाहा सहस्राणि सहस्रस्वाहुस्तवहेतयाः तासामि सार्वः पराज्ञामकाग्ने असङ्ख्याता सहस्राणि ये रुद्राध्वम्यां तेषां सहस्रेण धर्माः निकर्मसि। ॐ नमः शिवाय, ॐ नमः शिवाय, ॐ नमः शिवाय, ॐ नमः शिवाय।